विद्यामन्त्रयोगम् शिवाभ्यापम् सुन्दररूपिणी मन्त्ररूपिणी महादेवदायिनी शुभामन्त्रे वेदप्रदायिनी कालधारणायिनी एकप्रदा वदनायिनी मंगलारूपिणी मातंगिनी देवसुराधिनी कृपानन्दां वल्लभे देवी माधारूपिणी देववल्लवी निर्भच्छन्दरूपिणी महादेवताम् शुभं मन्त्रं मार्गां दशमं देवतां सम् आधरभजने देवी मन्त्रां शुभं देवदायिनी शुभाद्यं मन्त्रकारुण्यं सर्वदेवतां दुर्गाज्ञावल्लवी शुभं प्रदं वेदप्रदायिनी सर्वमङ्गले रूपिणी देवलङ्काररूपिणी देवतां सर्वमङ्गलायं शुभं मन्त्रायं वेदालङ्गप्रदर्शनं शुभं देवताम् एकवल्लवी कृपालङ्गिनी माधवरनागिनी एकप्रभत्यो सुन्दर प्रकस्पति सान्दरूपिणी धर्मलङ्गप्रभागिनी शुभं मङ्गलरूपम् आदिशङ्कर परमरूपम् आदिशङ्कर परमरूपम् देवतां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणी नमस्ते भावत्रभजं शुभं मन्त्रं शुभलक्ष्मी योगी ममतारम् मवद्यां शुभाद्यारूपं महादेवम् उपस्थां शुभं मन्त्रम् ॐ हृदयं स्वालारवदं चम्बूदवदं सर्ववदं कृपावदप्रदाय वदवदप्रदा सन्दराशप्सन्दरबुधेः एह प्रवच्यो वादनं ब्रह्मवाशम् शुद्राधनं शुभं मङ्गलं सर्वेश्वरे मादलङ्गिनी महादेवदायिनी देववल्लभरूपं सुभागम्यप्रदासनम् उवासं सर्वदेवी मादङ्गिनी दुर्गा सर्वदेवच्छन्दी मा सर्वदेवप्रदायिनी देववल्लभी शुरुभिनी मयानी मातृशुभागिनी एकं पासन्दकुजेलवदनं प्रसन्नेतासान्दकुबेरं प्रदनयागिनी सर्वलङ्काररूपं महाकालरूपं सर्वदोषरूपं मयानत्तर्मदेवताम् ॐ महादेवी सरस्वते मादलङ्गिनी सर्वरूपागिनी
देवलङ्काररूपं महादेवी सरस्वती सामुण्डी पातालरूपं भैरवरूपिणी महादेवी सरस्वती ॐ भयङ्करे भादवस्तं सुमङ्गले सूक्ष्मवल्लभी देवताम् सूक्ष्मवल्लभी देवताम् ॐ भगवद्पदं शुभं मार्हत्रिकालं प्रदक्षन्त्रयाहं शुभमन्त्रपुरायणम् एकरुद्रं लक्ष्मीकटाक्षं वैराग्यं शुभमङ्गलं देवमङ्गलं सर्वमङ्गलरूपिणी